प्रभाविप्रेक्षमाणस्य वनं पुष्पितपादपं विचिन्वतस्य वैदेहीं किञ्चित् शेषानि चाभवतु षडङ्गवेदविदुषां ऋतुप्रवरयाजिनां शुश्राव ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम् अथ मङ्गलवारित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुः दशग्रीवो महाबलः विबुध्यति यथा कालम् राक्षसेन्द्रः प्रतापवान् श्रस्तमाल्याम्बरधरः वैदेही मन्वचिन्तयतु भृशम् नियुक्तस्तस्याम् च मदनेन मदोत्कटः न सतम् राक्षसकामम् शशाकात्मनि गूहितुम् स सर्वाभरणैर्युक्तः विभ्रत्रियमनुत्तमाम् ताम् नगैर्बहुभिर्दुष्टाम् सर्वपुष्पफलोपगैः वृताम् पुष्करिणीभिश्च नानापुष्पोपशोभिताम् सदा मदैश्च विहगैः विचित्राम् परमाद्भुताम् ईहामृगैश्च विविधैः जुष्टाम् दृष्टिमनोहरैः वीधीः सम्प्रेक्षमाणस्य मणिकाञ्चनतोरणाः नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् अङ्गनाशतमात्रम् तु तम् व्रजन्तमनुव्रजतु महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः दीपिकाः काञ्चनीः काश्चिज्जगृहः तत्र योषितः बालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैरपि भृङ्गारैर्जह्रः सलिलमग्रतः मण्डलाग्रान् वृतीञ्चैव गृह्याण्याः पृच्छतो ययुः काचिद्रत्नमयीं स्थालीं पूर्णाम् पानस्य भाविनी दक्षिणा दक्षिणेनैव तदाजग्राह पाण्या राजहंसप्रतीकाशम् क्षत्रम् पूर्णशिशिप्रभम् सवर्णदण्डमपरा गृहीत्वा पृष्ठतो एव निद्रामदपरीताक्ष्यो रावणस्योत्तमा स्त्रियः अनुजग्मः पतिम् वीरम् घनम् विद्युल्लता इव या विद्भारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णम् व्योमदशेषेण निद्रया च शुभाननाः स्वेदकृष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः प्रयान्तम् नैरुतपतिम् नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रियभार्यास्तमन्वयुः स च कामपराधीनः प्रतिस्तासाम् महाबलः सीतासक्तमनः मन्दुः मदाञ्जितगतिर्बभौ ततः काञ्चीनिनादम् च नूपुराणाञ्च निःस्वनम् शुश्रावपरमस्त्रीणाम् सकपिर्मारुतात्मजः तञ्चाप्रतिमकर्माणम् अचिञ्च्य बलपौरुषम् द्वारदेशमनुप्राप्तम् ददर्श हनुमान् कपिः दीपिकाभिरणीकाभिः समन्तादवभासितम् गन्धतैलावसिक्ताभिः ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तम् जिह्मताम्रायते क्षणम् समक्षमिव कन्दर्पम् अपविद्धशरासनम् मथितामृतपेनाभम् अर्जोवस्त्रमुत्तमम् सलीलमनुकर्षन्तम् विमुक्तम् सक्तमङ्गदे तम् पत्रविडपे लीनः पत्रपुष्पघनावृतः समीपमिव सङ्क्रान्तम् निज्जातुमुपचक्रमे अवेक्षमाणस्तु ततो ददर्शकविकुञ्जरः रूपयौवनसम्पन्नाः रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः तन्मृगद्विजसङ्घृष्टम् प्रविष्टप्रमदावनम् क्षीपो विचित्राभरणः शङ्कुकर्णो महाबलः येन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः परमनारीभिः ताराभिरिव चन्द्रमाः तन्ददर्श महातेजाः तेजोवन्तम् महाकपिः रावणोऽयम् महाबाहुरिति सञ्चिन्त्य वानरः अवप्लुतो महातेजा हनुमान् मारुतात्मजः स तथाप्युग्रतेजास्तम् निर्धूतस्तस्य तेजसा अत्र गुह्यान्तरे सक्तः हनुमान् संवृतो भवत् स तामसितकेशान्ताम् शुश्रोणीम् संहतस्तनीम्
विदृक्षरसितापाङ्गाम् उपावर्तत रावणः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टादश सर्गः आपदामुपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् वियत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जेतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्य आक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः नरावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि शतां सर्वरक्षसां श्रीरामाय नमो नमः।